द्विसप्ततितमः सर्गः। अथ द्विसप्ततितमः सर्गः। तं शयानं नरव्याघ्रं निद्रानाभ्यगमत्तदा चिन्तयानमनेकार्थं रामगीतमनुत्तमम्। तस्य शब्दं सुमधुरं तन्त्रीलयसमन्वितम् श्रुत्वा रात्रिर्जगामाशु शत्रुघ्नस्य महात्मनः। तस्यां रजन्यां व्युष्टायां कृत्वा पौर्वाण्यक्रमम् उवाच प्राञ्जलिर्वाक्यं शत्रुघ्नो मुनिपुङ्गवम्। भगवन् द्रष्टुमिच्छामि राघवं रघुनन्दनम् त्वयानुज्ञातुमिच्छामि सहैभिः संशितव्रतैः। इत्येवं वादिनं तं तु शत्रुघ्नं शत्रुसूदनं वाल्मीकिः सम्परिष्वज्य विससर्ज स राघवम्। सोऽभिवाद्य मुनिश्रेष्ठं रथमारुह्य सुप्रभम् अयोध्यामगमत्तूर्णं राघवोत्सुकदर्शनः। सप्रविष्टा पुरीं रम्यां श्रीमानिक्ष्वाकुनन्दन प्रविवेश महाबाहुर्यत्र रामो महाद्युतिः। स रामं मन्त्रिमध्यस्थं पूर्णचन्द्रनिभाननं पश्यन्नमरमध्यस्थं सहस्रनयनं यथा। सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा उवाच प्राञ्जलिर्भूत्वा रामं सत्यपराक्रमम्। यदा ज्ञप्तं महाराज सर्वं तत्कृतवानहं हतः सलवणः पापः पुरी चास्य निवेशिता। द्वादशैतानि वर्षाणि त्वां विना रघुनन्दन नोत्सहेयमहं वस्तुं त्वया विरहितो नृप। समे प्रसादं काकुत्स्थ कुरुष्वामित विक्रम मातृहीनो यथा वत्सो न चिरं प्रवसाम्यहम्। एवं ब्रुवाणं शत्रुघ्नं परिष्वज्येदमब्रवीत् मा विषादं कृताः शूर नैतत् क्षत्रियचेष्टितम्। नावसीदन्ति राजानो विप्रवासे सुराघव प्रजा च परिपाल्या हि क्षात्रधर्मेण राघव। काले काले तु मां वीर अयोध्यामवलोकितुम् आगच्छत्वं नरश्रेष्ठ गन्तासि च पुरं तव। ममापि त्वं सुदयितः प्राणैरपि न संशयः अवश्यं करणीयं च राज्यस्य परिपालनम्। तस्मात् त्वं वस काकुत्स्थ सप्तरात्रं मया सह ऊर्ध्वं गन्तासि मधुरां सभृत्य बलवाहनः। रामस्यैतद्वचः श्रुत्वा धर्मयुक्तं मनोनुगं शत्रुघ्नो दीनया वाचा बाढमित्येव चाब्रवीत्। सप्तरात्रं च काकुत्स्थो राघवस्य यथाज्ञया उष्य तत्र महेश्वासो गमनायोपचक्रमे। आमन्त्र्य तु महात्मानं रामं सत्यपराक्रमम् भरतं लक्ष्मणं चैव महारथमुपारुहत्। दूरं पद्भ्यामनुगतो लक्ष्मणेन महात्मना
तेन च शत्रुघ्नो जगामाशु पुरीं तदा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 270तमः सर्गः। अथ 370तमः सर्गः। प्रस्थाप्य तु स शत्रुघ्नं भ्रातृभ्यां सह राघवः प्रमुमोद सुखी राज्यं धर्मेण परिपालयन्। ततः कतिपयाः सुवृद्धो जानपदो द्विजः मृतं बालमुपादाय राजद्वारमुपागमत्। रुदन् बहुविधा वाचः स्नेह दुःख समन्वितः असकृत् पुत्र पुत्रेति वाक्यमेतदुवाचः। किं नु मे दुष्कृतं कर्म पुरा देहान्तरे कृतं यदहं पुत्रमेकं तु पश्यामि निधनं गतम्। अप्राप्त यौवनं बालं पंचवर्षसहस्रकम् अकाले कालमापन्नं मम दुःखाय पुत्रक। अल्पैरहोभिर्निधनं गमिष्यामि न संशयः अहं च जननी चैव तव शोकेन पुत्रक। न स्मराम्यनृतं युक्तं न च हिंसा स्मराम्यहं सर्वेषां प्राणिनां पापं न स्मरामि कदाचन। केनाद्य दुष्कृतेनायं बाल एव ममात्मजः अकृत्वा पितृकार्याणि गतो वैवस्वतक्षयम्। नेदृशं दृष्टपूर्वं मे श्रुतं वा घोरदर्शनं मृत्युरप्राप्तकालानां रामस्य विषयैह्ययम्। रामस्य दुष्कृतं किञ्चिन् महदस्ति न संशयः यथा हि विषयस्थानां बालानां मृत्युरागतः। नैहन्य विषयस्थानां बालानां मृत्युतो भयम् सौराजन् जीवयस्वैनं बालं मृत्युवशं गतम्। राजद्वारि मरिष्यामि पत्न्या सार्धमनाथवत् ब्रह्महत्या ततो राम समुपेत्य सुखी भव। भ्रातृभिः सहितो राजन् दीर्घमायुरवाप्स्यसि उषिताः स्मा सुखं राज्ये तवास्मिन् सुमहाबल। इदं तु पतितं तस्मात् तव राम वशे स्थितान् कालस्य वशमापन्नाः स्वल्पं हि नहिनः सुखम्। सम्प्रत्यनाथो विषय इक्ष्वाकूणां महात्मनां रामं नाथमिहासाद्य बालान्तकरणं ध्रुवम्। राजदोषैर्विपद्यन्ते प्रजाय्य विधिपालिताः असद्वृत्ते हि नृपतावकाले म्रियते जनः। यद्वा पुरेष्वयुक्तानि जना जनपदेषु च कुर्वते न च रक्षास्ति तदा कालकृतं भयम्। सुव्यक्तं राजदोषो हि भविष्यति न संशयः पुरे जनपदे चापि तथा बालवधोऽयम्। एवं बहुविधैर्वाक्यैरुपरुध्य मुहुर्मुहुः राजानं दुःखसन्तप्तं सुतं तमुपगूहति। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 370
चतुस्सप्ततितमः सर्गः। अथ चतुस्सप्ततितमः सर्गः। तथा तु करुणं तस्य द्विजस्य परिदेवनं शुश्राव राघवः सर्वं दुःखशोकसमन्वितं। स दुःखेन च सन्तप्तो मन्त्रिणस्तानुपाह्वयत् वसिष्ठं वामदेवं च भ्रातॄंश्च सह नैगमान्। ततो द्विजा वसिष्ठेन सार्धमष्टौ प्रवेशिताः राजानं देवसङ्काशं वर्धस्वेति ततो ब्रुवन्। मार्कण्डेयोऽथ मौद्गल्यो वामदेवश्च कश्यपः कात्यायनोऽथ जावालिर्गौतमो नारदस्तथा। एते द्विजर्षभाः सर्वे आसनेषुपवेशिताः महर्षीन् समनुप्राप्तानभिवाद्य कृताञ्जलिः। मन्त्रिणो नैगमाश्चैव यथार्हमनुकूलतः तेषां समुपविष्टानां सर्वेषां दीप्ततेजसाम्। राघवः सर्वमाचष्टे द्विजोऽयमुपरोधते तस्य तद्वचनं श्रुत्वा राज्ञो दीनस्य नारदः। प्रत्युवाच शुभं वाक्य मृषीणां सन्निधौ स्वयं शृणु राजन् यथा काले प्राप्तो बालस्य संक्षयः। श्रुत्वा कर्तव्यतां राजन् कुरुष्व रघुनन्दन पुरा कृतयुगे राजन् ब्राह्मणा वै तपस्विनः। अब्राह्मणस्तदा राजन् न तपस्वी कथञ्चन तस्मिन् युगे प्रज्वलिते ब्रह्मभूते त्वनावृते। अमृत्यवस्तदा सर्वे यज्ञिरे दीर्घदर्शिनः ततस्त्रेतायुगं नाम मानवानां वपुष्मताम्। क्षत्रिया यत्र जायन्ते पूर्वेण तपसान्विताः वीर्येण तपसा चैव तेऽधिकाः पूर्वजन्मनि। मानवा ये महात्मानः तत्र त्रेतायुगे युगे ब्रह्मक्षत्रं च तत्सर्वं यत्पूर्वमवरं च यत्। युगयोरुभयोरासीत् समवीर्य समन्वितम् अपश्यन्तस्तु ते सर्वे विशेषमधिकं ततः। स्थापनं चक्रिरे तत्र चातुर्वर्ण्यस्य सम्मतम् तस्मिन् युगे प्रज्वलिते धर्मभूते ह्यनावृते। अधर्मः पादमेकं तु पातयत् पृथिवीतले अधर्मेण हि संयुक्तस्तेजो मन्दं भविष्यति। आमिषं यच्च पूर्वेषां राजसं च मलं भृशम् अनृतं नाम तद्भूतं पादेन पृथिवीतले। अनृतं पातयित्वा तु पादमेकमधर्मतः ततः प्रादुष्कृतं पूर्वमायुषः परिनिष्ठितम्। पातिते त्वनृते तस्मिन्नधर्मेण महीतले शुभान्येवाचरन् लोकः सत्यधर्मपरायणः। त्रेतायुगे च वर्तन्ते ब्राह्मणाः क्षत्रियाश्च ये तपोतप्यन्तते सर्वे शुश्रूषामपरे जनाः। स्वधर्मः परमस्तेषां वैश्यशूद्रं तदागमत्
पूजां च सर्ववर्णानां शूद्राश्चक्रुर्विशेषतः एतस्मिन्नन्तरे तेषामधर्मे चान्द्रिते च ततः पूर्वे पुनर्ह्रास मगमन् नृपसत्तमा ततः पादमधर्मस्य द्वितीयमवतारयत् ततो द्वापरसंख्यासा युगस्य समजायत तस्मिन् द्वापरसंख्ये तु वर्तमाने युगक्षये अधर्मश्चानृतं चैव बवृधे पुरुषर्षभ अस्मिन् द्वापरसंख्याने तपो वैश्यान् समाविशत् त्रिभ्यो युगेभ्यस्त्रीन् वर्णान् क्रमाद्वै तप आविशत् त्रिभ्यो युगेभ्यस्त्रीन् वर्णान् धर्मश्च परिनिष्ठितः न शूद्रो लभते धर्मं युगतस्तु नरर्षभ हीनवर्णो नृपश्रेष्ठ तप्यते सुमहत्तपः भविष्यच्छूद्रयोन्यां हि तपश्चर्यां कलौ युगे अधर्मः परमो राजन् द्वापरे शूद्रजन्मनः स वै विषयपर्यन्ते तव राजन् महातपाः अद्य तप्यति दुर्बुद्धिः स्तेन बालबधो ह्ययम् यो ह्य धर्ममकार्यं वा विषये पार्थिवस्य तु करोति चाश्रीमूलं तत् पुरे वा दुर्मतिर्नरः क्षिप्रं च नरकं याति स च राजा न संशयः अधीतस्य च तप्तस्य कर्मणः सुकृतस्य च षष्ठं भजति भागं तु प्रजाधर्मेण पालयन् षड्भागस्य च भोक्तासौ रक्षते न प्रजाः कथं सत्वं पुरुषशार्दूल मार्गस्व विषयं स्वकम् दुष्कृतं यत्र पश्येथा तत्र यत्नं समाचर एवं चेत् धर्मवृद्धिश्च नृणां चायुर्विवर्धनं भविष्यति नरश्रेष्ठ बालस्यास्य च जीवितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 74तमः सर्गः। अथ 75तमः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा मृतमयं यथा प्रहर्षमतुलं लेवे लक्ष्मणं चेदमब्रवीत् गच्छ सौम्य द्विजश्रेष्ठं समाश्वासय सुब्रत बालस्य च शरीरं तत् तैलद्रौण्यां निधापय गन्धैश्च परमोदारैः स्थैलैश्च सुसुगन्धिभिः यथा न क्षीयते बालस्तथा सौम्य विधीयताम् यथा शरीरो बालस्य गुप्तः सन् क्लिष्टकर्मणः विपत्तिः परिभेदो वा न भवेच्च तथा कुरु एवं सन्दिश्य काकुत्स्थो लक्ष्मणं शुभलक्षणं मनसा पुष्पकं दद्यावा गच्छेति महायशाः इंगितं स तु विज्ञाय पुष्पको हेमभूषितः आजगाम मुहूर्तेन समीपे राघवस्य वै सोऽब्रवीत् प्रणतो भूत्वा अयमस्मि नराधिप वश्यस्तव महाबाहो किंकरः समुपस्थितः भाषितं रुचिरं श्रुत्वा पुष्पकस्य नराधिप
महर्षीन् स विमानं सोऽध्यरोहत धनुर्गृहीत्वा तूणी च खड्गं च रुचिरप्रभं निक्षिप्य नगरे चैतौ सौमित्रे भरता बुभौ प्रायात् प्रतीचीं हरितं विचिन्वंश्च ततस्ततः उत्तरामगमन् श्रीमान् दिशं हिमवतावृताम् अपश्यमानस्तत्रापि स्वल्पमप्यथ दुष्कृतम् पूर्वामपि दिशं सर्वा मथा पश्यन्नराधिपः प्रविशुद्ध समाचारा मादर्शतल निर्मलाम् पुष्पकस्थो महाबाहु सदा पश्यन्नराधिपः दक्षिणां दिशमाक्रामत् ततो राजर्षि नन्दनः शैवलस्योत्तरे पार्श्वे ददर्श सुमहत्सरः तस्मिन् सरसि तप्यन्तं तापसं सुमहत्तपः ददर्श राघवः श्रीमान् लम्बमानमधोमुखम् राघवस्तमुपागम्य तप्यन्तं तप उत्तमम् उवाच च नृपो वाक्यं धन्यस्त्वमसि सुब्रतो कस्यां योन्यां तपो वृद्ध वर्तसे दृढ विक्रम कौतूहलात् त्वां पृच्छामि रामो दाशरथिर्ह्यहम् कोऽर्थो मनीषितस्तुभ्यं स्वर्गलाभो परोऽथवा वराश्रयो यदर्थं त्वं तपस्यन्यैः सुदुश्चरम् यमाश्रित्य तपस्तप्तं श्रोतुमिच्छामि तापस ब्राह्मणो वासि भद्रं ते क्षत्रियो वासि दुर्जयः वैश्यस्तृतीयो वर्णो वा शूद्रो वा सत्यवाग् भव इत्येवमुक्तः स नराधिपेन अवाक्षिरादाशरथाय तस्मै उवाच जातिं नृपपुङ्गवाय यत्कारणं चैव तपः प्रयत्नः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे पंचसप्ततितमः सर्गः। अथ षट्सप्ततितमः सर्गः। तस्य तद्वचनं श्रुत्वा रामस्याक्लिष्टकर्मणः अवाक्षिरास्तथा भूतो वाक्यमेतदुवाचः। शूद्रयोन्यां प्रजातोऽस्मि तप उग्रं समास्थितः देवत्वं प्रार्थये राम सशरीरो महायशः। नो मिथ्याहं वदे राम देवलोकजिगीषया शूद्रं मां विद्धि काकुत्स्थ शम्बूकं नाम नामतः। भाषतस्तस्य शूद्रस्य खड्गं सुरुचिरप्रभं निष्कृष्य कोशात् विमलं शिरश्चिच्छेद राघवः। तस्मिन् शूद्रे हते देवाः सेन्द्राः साग्निपुरोगमाः साधु साध्विति काकुत्स्थं ते शशंशुर्मुहुर्मुहुः। पुष्पवृष्टिर्महत्यासीत् दिव्यानां सुसुगन्धिनां पुष्पाणां वायुमुक्तानां सर्वतः प्रपपातः। सुप्रीताश्चाब्रुवन् रामं देवाः सत्यपराक्रमं सुरकार्यमिदं देव सुकृतं ते महामते। गृहाण च परं सौम्य
यं त्वमिच्छस्यरिन्दम स्वर्गभाङ् नै शूद्रोऽयं त्वत्कृते रघुनन्दन देवानां भाषितं श्रुत्वा रामः सत्यपराक्रमः उवाच प्राञ्जलिर्वाक्यं सहस्राक्षं पुरन्दरम् यदि देवाः प्रसन्ना मे द्विजपुत्रः सजीवतु दिशन्तु वरमेतं मे ईप्सितं परमं मम ममापचारात् बालोऽसौ ब्राह्मणस्यैकपुत्रकः अप्राप्तकालः कालेन नीतो वैवस्वतक्षयम् तं जीवयत भद्रं वो नानृतं कर्तुमर्हथ द्विजस्य संश्रुतोऽर्थो मे जीवयिष्यामि ते सुतम् राघवस्य तु तद्वाक्यं श्रुत्वा विबुधसत्तमाः प्रत्यूचु राघवं प्रीता देवाः प्रीतिसमन्वितम् निर्वृत्तो भव काकुत्स्थ सोऽस्मिन्नहनि बालकः जीवितं प्राप्तवान् भूयः समेतश्चापि बन्धुभिः यस्मिन् मुहूर्ते काकुत्स्थ शूद्रोऽयं विनिपातितः तस्मिन् मुहूर्ते बालोऽसौ जीवेन समयुज्यत स्वस्ति प्राप्नुहि भद्रं ते साधुयाम नरर्षभ अगस्त्यस्याश्रमपदं द्रष्टुमिच्छामि राघव तस्य दीक्षा समाप्ता हि ब्रह्मर्षेः सुमहाद्युतेः द्वादशं हि गतं वर्षं जलशय्यां समासतः काकुत्स्थो तद्गमिष्यामो मुनिं समभिनन्दितुं त्वं चापि गच्छ भद्रं ते द्रष्टुं तमृषि सत्तमम् स तथेति प्रतिज्ञाय देवानां रघुनन्दनः आरुरोह विमानं तं पुष्पकं हेमभूषितम् ततो देवाः प्रयातास्ते विमानैर्बहुविस्तरैः रामोऽप्यनुजगामाशु कुम्भयोनेस्तपोवनम् दृष्ट्वा तु देवान् सम्प्राप्तान् अगस्त्यस्तपसां निधिः अर्चयामास धर्मात्मा सर्वांस्तान् अविशेषतः प्रतिगृह्य ततः पूजां सम्पूज्य च महामुनिं जग्मुस्ते त्रिदशा हृष्टा नाकपृष्ठं सहानुगाः गतेषु तेषु काकुत्स्थः पुष्पकादवरुह्य च ततोऽभिवादयामास अगस्त्यमृषि सत्तमम् सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा आतिथ्यं परमं प्राप्य निशसाद नराधिपः तमुवाच महातेजाः कुम्भयोनिर्महातपाः स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव त्वं मे बहुमतो राम गुणैर्बहुभिरुत्तमैः अतिथिः पूजनीयश्च मम राजन् हृदि स्थितः सुराहि कथयन्ति त्वामागतं शूद्रघातिनं ब्राह्मणस्य तु धर्मेण त्वया जीवापितः सुतः उष्यतां चेहरजनीं सकाशे मम राघव प्रभाते पुष्पकेण त्वं गन्तासि पुरमेव हि
त्वं हि नारायणः श्रीमान्स्त्वयि सर्वं प्रतिष्ठितम् त्वं प्रभुः सर्वदेवानां पुरुषस्त्वं सनातनः इदं चाभरणं सौम्य निर्मितं विश्वकर्मणा दिव्यं दिव्येन वपुषा दीप्यमानं स्वतेजसा प्रतिगृह्णीष्व काकुत्स्थ मत्प्रियं कुरु राघव दत्तस्य हि पुनर्दाने सुमहत् फलमुच्यते भरणे हि भवान् शक्तः फलानां महतामपि त्वं हि शक्तस्तारयितुं सेन्द्रानपि दिवौकसः तस्मात् प्रदास्ये विधिवत् तत्प्रतीच्छ नराधिप अथोवाच महात्मानमीक्ष्वाकूणां महारथः रामो मतिमतां श्रेष्ठः क्षत्रधर्ममनुस्मरन् प्रतिग्रहोऽयं भगवन् ब्राह्मणस्याविगर्हितः क्षत्रियेण कथं विप्र प्रतिग्राह्यं भवेत् ततः प्रतिग्रहो हि विप्रेन्द्र क्षत्रियाणां सुगर्हितः ब्राह्मणेन विशेषेण दत्तं तद्वक्तुमर्हसि एवमुक्तस्तु रामेण प्रत्युवाच महान् ऋषिः आसन् कृतयुगे राम ब्रह्मभूते पुरायुगे अपार्थिवाः प्रजाः सर्वाः सुराणां तु शतक्रतुः ताः प्रजा देवदेवेशं राजार्थं समुपाद्रवन् सुराणां स्थापितो राजा त्वया देव शतक्रतुः प्रयच्छास्मासु लोकेश पार्थिवं नरपुङ्गवं यस्मै पूजां प्रयुञ्जाना धूतपापाश्चरेमहि न बसामो विना राज्ञा एष नो निश्चयः परः ततो ब्रह्मासुरश्रेष्ठो लोकपालान् सभासवान् समाहूयाब्रवीत् सर्वान् स्तेजो भागान् प्रयच्छत ततो ददुर्लोकपालाः सर्वे भागान् स्वतेजसः अक्षुपच्च ततो ब्रह्मा यतो जातः क्षुपो नृपः तं ब्रह्मा लोकपालानां समांशैः समयोजयत् ततो ददौ नृपं तासां प्रजानामीश्वरं क्षुपम् तत्रैन्द्रेण च भागेन महिमाज्ञापयन् नृपः वारुणेन तु भागेन वपुः पुष्यति पार्थिवः कौवेरेण तु भागेन वित्तपाभां ददौ तदा यस्तु याम्यो भवद्भागस्तेन शास्ति स्म सः प्रजाः तत्रैन्द्रेण नरश्रेष्ठ भागेन रघुनन्दन प्रतिगृह्णीष्व भद्रं ते तारणार्थं मम प्रभो तद्रामः प्रतिजग्राह मुनेस्तस्य महात्मनः दिव्यमाभरणं चित्रं प्रदीप्तमिव भास्करं प्रतिगृह्य ततो रामस्तदाभरणमुत्तमम् आगमं तस्य दीप्तस्य प्रष्टुमेवोपचक्रमे अत्यद्भुतमिदं दिव्यं वपुषा युक्तमद्भुतम् कथं वा भवता प्राप्तं कुतो वा केन वा हृतं कौतूहलतया ब्रह्मन् पृच्छामि त्वां महायशः
आश्चर्याणां बहूनां हि निधि परमको भवान् एवं ब्रुवति काकुत्स्थे मुनिर्वाक्यमथा ब्रवीत् शृणु राम यथा वृत्तं पुरा त्रेतायुगे युगे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षट्सप्ततितमः सर्गः। अथ सप्तसप्ततितमः सर्गः। पुरा त्रेतायुगे राम बभूव बहुविस्तरम् समन्तात् योजनशतं विमृगं पक्षिवर्जितम् तस्मिन् निर्मानुषेरण्ये कुर्वाणस्तप उत्तमम् अहमाक्रमितुं सौम्य तदरण्यमुपागमम् तस्य रूपमरण्यस्य निर्देष्टुं न शशाक फलमूलैः सुखास्वादैर्बहुरूपैश्च पादपैः तस्यारण्यस्य मध्ये तु सरोयोजनमायतम् हंसकारण्डवाकीर्णम् चक्रवाकोपशोभितम् पद्मोत्पलसमाकीर्णम् समतिक्रान्तशैवलम् तदाश्चर्यमिवात्यर्थम् सुखास्वादमनुत्तमम् अरजस्कं तदक्षोभ्यम् श्रीमत्पक्षिगणायुतम् तस्मिन् सरः समीपे तु महदद्भुतमाश्रमम् पुराणं पुण्यमत्यर्थम् तपस्विजनवर्जितम् तत्राहमवसं रात्रिम् नैदाघीं पुरुषर्षभ प्रभाते कल्यमुत्थाय सरस्तदुपचक्रमे अथा पश्यं शवं तत्र सुपुष्टमरजः क्वचित् तिष्ठन्तं परया लक्ष्म्या तस्मिन् स्तोयाशये नृप तमर्थं चिन्तयानोऽहं मुहूर्तं तत्र राघव विष्ठितोऽस्मि सरस्तीरे किं न्विदं स्यादिति प्रभो अथा पश्यं मुहूर्तात्तु दिव्यमद्भुतदर्शनम् विमानं परमोदारं हंसयुक्तं मनोजवम् अत्यर्थं स्वर्गिणं तत्र विमाने रघुनन्दन उपास्तेऽप्सरसां वीर सहस्रं दिव्यभूषणम् गायन्ति काचिद् रम्याणि बाधयन्ति तथा पराः मृदङ्गवीणापणवान् नृत्यन्ति च तथा पराः अपराश्चन्द्ररश्म्याभैर्हेमदण्डैर्महाधनैः दोधूयुर्बदनं तस्य पुण्डरीकनिवेक्षणाः ततः सिंहासनं हित्वा मेरुकूटमिवांशुमान् पश्यतो मे तदा राम विमानादवरुह्य च तं शवं भक्षयामास स स्वर्गी रघुनन्दन ततो भुक्त्वा यथा कामं मांसं बहुसुपीवरम् अवतीर्य सरः स्वर्गी संस्पृष्टुमुपचक्रमे उपस्पृश्य यथा न्यायम् स स्वर्गी रघुनन्दन आरोढुमुपचक्राम विमानवरमुत्तमम् तमहं देवसङ्काश मारोहन्तमुदीक्ष्य वै अथाहमब्रुवं वाक्यम् तमेव पुरुषर्षभ को भवान् देवसङ्काश आहारश्च विगर्हितः त्वयेदं भुज्यते सौम्य
किमर्थं वक्तुमर्हसि कस्य स्यादीदृशो भाव आहारो देवसम्मतः आश्चर्यं वर्तते सौम्य श्रोतुमिच्छामि तत्त्वतः नाहमौपैकं मन्ये तव भक्ष्यमिमं शवम् इत्येवमुक्तः स नरेन्द्रनाकी कौतूहलात् सुनृतया गिरा च श्रुत्वा च वाक्यं मम सर्वमेतत् सर्वं तथा चाकथयन्ममेति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे सप्तसप्ततितमः सर्गः। अथ अष्टसप्ततितमः सर्गः। श्रुत्वा तु भाषितं वाक्यं मम रामशुभाक्षरम् प्राञ्जलिः प्रत्युवाचेदं स स्वर्गी रघुनन्दन शृणु ब्रह्मन् पुरावृत्तं ममैतत् सुखदुःखयोः अनतिक्रमणीयं च यथा पृच्छसि मां द्विज। पुरा वैदर्भको राजा पिता मम महायशः सुदेव इति विख्यात स्त्रिषु लोकेषु वीर्यवान् तस्य पुत्रद्वयं ब्रह्मन् द्वाभ्यां स्त्रीभ्यामजायत अहं श्वेत इति ख्यातो यवीयान् सुरथोऽभवत्। ततः पितरि स्वर्याते पौरा मामभ्यषेचयन् तत्राहं कृतवान् राज्यं धर्म्यं च सुसमाहितः। एवं वर्षसहस्राणि समतीतानि सुब्रत राज्यं कारयतो ब्रह्मन् प्रजाधर्मेण रक्षतः। सोऽहं निमित्ते कस्मिंश्चित् विज्ञातायुर्द्विजोत्तम कालधर्मं हृदि न्यस्य ततो वनमुपागमम्। सोऽहं वनमिदं दुर्गं मृगपक्षिविवर्जितं तपश्चर्तुं प्रविष्टोऽस्मि समीपे सरसः शुभे। भ्रातरं सुरथं राज्ये अभिषिच्य महीपतिम् इदं सरः समासाद्य तपस्तप्तं मया चिरम्। सोऽहं वर्षसहस्राणि तपस्त्रीणि महावने तप्त्वा सुदुष्करं प्राप्तो ब्रह्मलोकमनुत्तमम्। तस्ये मे स्वर्गभूतस्य क्षुत्पिपासे द्विजोत्तम बाधेते परमोदार ततोऽहं व्यथितेन्द्रियः। गत्वा त्रिभुवनश्रेष्ठं पितामहमुवाचः भगवन् ब्रह्मलोकोऽयं क्षुत्पिपासा विवर्जितः। कस्यायं कर्मणः पाकः क्षुत्पिपासानुगो ह्यहम् आहारः कश्च मे देव तन्मे ब्रूहि पितामह। पितामहस्तु मामाह तवाहारः सुदेवज स्वादूनि स्वानि मांसानि तानि भक्षय नित्यशः। स्वशरीरं त्वया पुष्टं कुर्वता तप उत्तमम् अनुक्तं रोहते श्वेत न कदाचिन्महामते। दत्तं न तेऽस्ति सूक्ष्मोऽपि तप एव निषेवसे तेन स्वर्गगतो वत्स बाध्यसे क्षुत्पिपासया। स त्वं सुपुष्टमाहारैः स्वशरीरमनुत्तमम् भक्षयित्वामृतरसं
तेन वृत्तिर्भविष्यति। यदा तु तद्वनं श्वेत अगस्त्यः स महान् ऋषिः आगमिष्यति दुर्धर्षस्तदा कृच्छ्राद् विमोक्ष्यसे। सहि तारयितुं सौम्य शक्तः सुरगणानपि किं पुनस्त्वां महाबाहो क्षुत्पिपासावशं गतम्। सोऽहं भगवतः श्रुत्वा देवदेवस्य निश्चयम् आहारं गर्हितं कुर्मि स्वशरीरं द्विजोत्तमा। बहून् वर्षगणान् ब्रह्मन् भुज्यमानमिदं मया क्षयं नाभ्येति ब्रह्मर्षे तृप्तिश्चापि ममोत्तमा। तस्य मे कृच्छ्रभूतस्य कृच्छ्रादस्माद् विमोक्षय अन्येषां न गतिर्यत्र कुम्भयोनिमृते द्विजम्। इदमाभरणं सौम्य तारणार्थं द्विजोत्तम प्रतिगृह्णीष्व भद्रं ते प्रसादं कर्तुमर्हसि। इदं तावत् सुवर्णं च धनं वस्त्राणि च द्विज भक्ष्यं भोज्यं च ब्रह्मर्षे ददाम्याभरणानि च। सर्वान् कामान् प्रयच्छामि भोगांश्च मुनिपुङ्गव तारणे भगवन्मह्यं प्रसादं कर्तुमर्हसि। तस्याहं स्वर्गिणो वाक्यं श्रुत्वा दुःखसमन्वितं तारणायोपजग्राह तदाभरणमुत्तमम्। मया प्रतिगृहीते तु तस्मिन्नाभरणे शुभे मानुषा पूर्वको देहो राजर्षेर्विननाशः। प्रणष्टे तु शरीरेऽसौ राजर्षिः परया मुदा तृप्तः प्रमुदितो राजा जगाम त्रिदिवं सुखम्। तेनेदं शक्रतुल्येन दिव्यमाभरणं मम तस्मिन्निमित्ते काकुत्स्थ दत्तमद्भुतदर्शनम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 870तमः सर्गः। अथ 79तमः सर्गः। तदद्भुततमं वाक्यं श्रुत्वागस्त्यस्य राघवः गौरवाद् विस्मयाच्चैव भूयः प्रष्टुं प्रचक्रमे। भगवंस्तद्वनं घोरं तपस्तप्यति यत्र सः श्वेतो वैदर्भको राजा कथं तदमृगद्विजम्। तद्वनं स कथं राजा शून्यं मनुजवर्जितं तपश्चर्तुं प्रविष्टः स श्रोतुमिच्छामि तत्त्वतः। रामस्य वचनं श्रुत्वा कौतूहलसमन्वितं वाक्यं परमतेजस्वी वक्तुमेवोपचक्रमे। पुरा कृतयुगे राम मनुर्दण्डधरः प्रभु तस्य पुत्रो महानासी दिक्ष्वाकुः कुलनन्दनः। तं पुत्रं पूर्वकं राज्ये निक्षिप्य भुवि दुर्जयं पृथिव्यां राजवंशानां भवकर्तेत्युवाच तम्। तथैव च प्रतिज्ञातं पितुः पुत्रेण राघव ततः परमसन्तुष्टो मनुः पुत्रमुवाच। प्रीतोऽस्मि परमोदार कर्ता चासि न संशयः दण्डेन च प्रजा रक्ष मा च दण्डमकारणे।
अपराधिषु यो दण्डः पात्यते मानवेषु वै सदण्डो विधिवन्मुक्तः स्वर्गं नयति पार्थिवम् तस्मात् दण्डे महाबाहो यत्नवान् भव पुत्रक धर्मो हि परमो लोके कुर्वतस्ते भविष्यति इति तं बहुसन्दिश्य मनुः पुत्रं समाधिना जगाम त्रिदिवं हृष्टो ब्रह्मलोकं सनातनम् प्रयाते त्रिदिवं तस्मिन् निक्ष्वाकुरमितप्रभः जनयिष्ये कथं पुत्रा निति चिन्तापरो भवतु कर्मभिर्बहुरूपैश्च तैस्तैर्मनुसुतस्तदा जनयामास धर्मात्मा शतं देवसुतोपमान् तेषामवरजस्तात सर्वेषां रघुनन्दन मूढश्चाकृतविद्यश्च न शुश्रूषति पूर्वजान् नाम तस्य च दण्डेति पिता चक्रेऽल्पमेधसः अवश्यं दण्डपतनं शरीरेस्य भविष्यति अपश्यमानस्तं देशं घोरं पुत्रस्य राघव विन्ध्यशैवलयोर्मध्ये राज्यं प्रादादरिन्दम स दण्डस्तत्र राजाभूत् रम्ये पर्वतरोधसे पुरं चाप्रतिमं राम न्यवेशयदनुत्तमम् पुरस्य चाकरोन्नाम मधुमन्तमिति प्रभो पुरोहितं तूषणशं वरयामास सुब्रतम् एवं स राजा तद्राज्यमकरोत् स पुरोहितः प्रहृष्टमनुजाकीर्णं देवराजो यथा दिवि ततः स राजा मनुजेन्द्रपुत्रः सार्धं च तेनोशनसा तदानीं चकार राज्यं सुमहान् महात्मा शक्रो दिवीवोशनसा समेतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 79तमः सर्गः। अथ 80तमः सर्गः। एतदाख्याय रामाय महर्षिः कुम्भसम्भवः अस्यामेवापरं वाक्यं कथायामुपचक्रमे। ततस्तदण्डः काकुत्स्थो बहुवर्षगणायुतम् अकरोत् तत्र दान्तात्मा राज्यं निहतकण्टकम्। अथ काले तु कस्मिंश्चित् राजा भार्गवमाश्रमं रमणीयमुपाक्राम चैत्रे मासि मनोरमे। तत्र भार्गवकन्यां स रूपेण प्रतिमां भुवि विचरन्तीं वनोद्देशे दण्डोपश्यदनुत्तमाम्। स दृष्ट्वा तां सुदुर्मेधा अनङ्गशरपीडितः अभिगम्य सुसंविघ्नां कन्यां वचनमब्रवीत्। कुतस्त्वमसि शुश्रोणि कस्य वासि सुता शुभे पीडितोऽहमनङ्गेन पृच्छामि त्वां शुभानने। तस्य त्वेवं ब्रुवाणस्य मोहोन्मत्तस्य कामिनः भार्गवी प्रत्युवाचेदं वचः सानुनयं त्विदम्। भार्गवस्य सुतां विद्धि देवस्याक्लिष्टकर्मणः अरजां नाम राजेन्द्र
ज्येष्ठामाश्रमवासिनीम् मां पृष बलाद् राजन् कन्या पितृवशाह्यहम् गुरुः पिता मे राजेन्द्र त्वं च शिष्यो महात्मनः व्यसनं सुमहत्क्रुद्धः सते दद्यान् महातपः यदि वान्यन्मया कार्यं धर्मदृष्टेन सत्पथा भरयस्व नरश्रेष्ठ पितरं मे महाद्युतिम् अन्यथा तु फलं तुभ्यं भवेद् घोराभिसंहितम् क्रोधेन हि पिता मेऽसौ त्रैलोक्यमपि निर्दहेत् दास्यते चानवद्याङ्ग तव मायाचितः पिता एवं ब्रुवाणामरजां दण्डः कामवशं गतः प्रत्युवाच मदोन्मत्तः शिरस्याधाय चाञ्जलिम् प्रसादं कुरु शुश्रोणि न कालं क्षेप्तुमर्हसि त्वत्कृते हि मम प्राणा विदीर्यन्ते वरानने त्वां प्राप्य तु बधो वापि पापं वापि सुदारुणम् भक्तं भजस्व मां भीरु भजमानं सुविह्वलम् एवमुक्त्वा तु तां कन्यां दोर्भ्यां प्राप्य बलात् बली विस्फुरन्तीं यथा कामं मैथुनायोपचक्रमे तमनर्थं महाघोरं दण्डः कृत्वा सुदारुणम् नगरं प्रययावाशु मधुमन्तमनुत्तमम् अरजापि रुदन्ती सा आश्रमस्याभिदूरतः प्रतीक्षते सुसन्त्रस्ता पितरं देवसन्निभम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 80तमः सर्गः। अथ 81तमः सर्गः। स मुहूर्तादुपश्रुत्य देवर्षिरमितप्रभः स्वमाश्रमं शिष्यवृतः क्षुधार्तः सन्न्यवर्तत। सोपश्यद रजां दीनां रजसा समविप्लुतां ज्योत्स्नामिव ग्रहग्रस्तां प्रत्यूषेण विराजतीम्। तस्य रोषः समभवत् क्षुधार्तस्य विशेषतः निर्दहन्निव लोकान् स्त्रीन् शिष्यांश्चैतदुवाचः। पश्यध्वं विपरीतस्य दण्डस्य विदितात्मनः विपत्तिं घोरसङ्काशां क्रुद्धादग्निशिखामिव। क्षयोऽस्य दुर्मतेः प्राप्तः सानुगस्य दुरात्मनः यः प्रदीप्तां हुताशस्य शिखां वै स्पर्ष्टुमर्हति। यस्मात् स कृतवान् पापमीदृशं घोरसंहितं तस्मात् प्राप्स्यति दुर्मेधाः फलं पापस्य कर्मणः। सप्तरात्रेण राजासौ सपुत्रबलवाहनः पापकर्म समाचारो बधं प्राप्स्यति दुर्मतिः। समन्ताद् योजनशतं विषयं चास्य दुर्मतेः धक्ष्यते पांसु वर्षेण महता पाकशासनः। सर्वसत्त्वानि यानीह स्थावराणि चराणि च महता पांसु वर्षेण विलयं सर्वतो गमन्। दण्डस्य विषयो यावत् तावत् सर्वं समुच्छ्रयम् पांसु वर्षमिवालक्ष्यं सप्तरात्रं भविष्यति।
इत्युक्त्वा क्रोधतां राक्षस्तमाश्रमनिवासिनं जनं जनपदान्तेषु स्थीयतामिति चाब्रवीत्। श्रुत्वा तूषणशो वाक्यं सोऽश्रमावसतो जनः निष्क्रान्तो विषयात् तस्मात् स्थानं चक्रेथ बाह्यतः। स तथोक्त्वा मुनिजना मरजामिदमब्रवीत् इहैव वसतुर्मेधे आश्रमे सुसमाहिता। इदं योजनपर्यन्तं सरः सुरुचिरप्रभम् अरजे विज्वरा भुङ्क्ष्व कालश्चात्र प्रतीक्ष्यताम्। त्वत्समीपे च ये सत्त्वा वासमेष्यन्ति तां निशाम् अवध्याः पांसुवर्षेण ते भविष्यन्ति नित्यदा। श्रुत्वा नियोगं ब्रह्मर्षेः सारजा भार्गवी तदा तथेति पितरं प्राह भार्गवं वृषदुःखिता। इत्युक्त्वा भार्गवो वास मन्यत्र समकारयत् तच्च राज्यं नरेन्द्रस्य सभृत्य बलवाहनम्। सप्ताहात् भस्मसात् भूतं यथोक्तं ब्रह्मवादिना तस्यासौ दण्डविषयो विन्ध्यः शैवलयोर्नृप। शप्तो ब्रह्मर्षिणा तेन वैधर्म्ये सहिते कृते ततः प्रभृति काकुत्स्थ दण्डकारण्यमुच्यते। तपस्विनः स्थिता ह्यत्र जनस्थानमतोऽभवत् एतत्ते सर्वमाख्यातं यन्मां पृच्छसि राघव। सन्ध्यामुपासितुं वीर समयो यति वर्तते एते महर्षयः सर्वे पूर्णकुम्भाः समन्ततः। कृतोदका नरव्याघ्र आदित्यं पर्युपासते सतैर्ब्राह्मणमभ्यस्तं सहितैर्ब्रह्मवित्तमैः रविरस्तङ्गतो राम गच्छोदकमुपस्पृश। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 81तमः सर्गः। अथ 82तमः सर्गः। ऋषेर्वचनमाज्ञाय रामः सन्ध्यामुपासितुम् अपाक्रामत्सरः पुण्यमप्सरो गणसेवितम्। तत्रोदकमुपस्पृश्य सन्ध्यामन्वास्य पश्चिमाम् आश्रमं प्राविशद् रामः कुम्भयोनेर्महात्मनः। तस्यागस्त्यो बहुगुणं कन्दमूलं तथौषधम् शाल्यादीनि पवित्राणि भोजनार्थमकल्पयत्। स भुक्तवान् नरश्रेष्ठ स्तदन्नममृतोपमम् प्रीतश्च परितुष्टश्च तां रात्रिं समुपाविशत्। प्रभाते कल्यमुत्थाय कृत्वान्निकमरिन्दमः ऋषिं समुपचक्राम गमनाय रघूत्तमः। अभिवाद्याब्रवीद् रामो महर्षिं कुम्भसम्भवम् आपृच्छे स्वां पुरीं गन्तुं मामनुज्ञातुमर्हसि। धन्योऽस्म्यनुग्रहीतोऽस्मि दर्शनेन महात्मनः द्रष्टुं चैवागमिष्यामि पावनार्थमिहात्मनः। तथा वदति काकुत्स्थे वाक्यमद्भुतदर्शनम् उवाच परमप्रीतो धर्मनेत्रस्तपोधनः।
अत्यद्भुतमिदं वाक्यं तव राम शुभाक्षरम् पावनः सर्वभूतानां त्वमेव रघुनन्दन मुहूर्तमपि राम त्वां येनुपश्यन्ति केचन पाविताः स्वर्गभूताश्च पूज्यास्ते त्रिदिवेश्वरैः ये च त्वां घोरचक्षुर्भिः पश्यन्ति प्राणिनो भुवि हतास्ते यमदण्डेन सद्यो निरयगामिनः ईदृशस्त्वं रघुश्रेष्ठ पावनः सर्वदेहिनां भुवि त्वां कथयन्तो हि सिद्धिमेष्यन्ति राघव त्वं गच्छारिष्टमव्यग्रः पन्थानमकुतो भयं प्रसादिराज्यं धर्मेण गतिर्हि जगतो भवान् एवमुक्तस्तु मुनिना प्राञ्जलिः प्रग्रहो नृपः अभ्यवादयत प्राज्ञस्तमृषिं सत्यशीलिनम् अभिवाद्य ऋषिश्रेष्ठं तांश्च सर्वांस्तपोधनान् अध्यारोहत्तदव्यग्रः पुष्पकं हेमभूषितम् तं प्रयान्तं मुनिगणा आशीर्वादैः समन्ततः अपूजयन् महेन्द्राभं सहस्राक्षमिवामराः स्वस्थः सदृशे रामः पुष्पके हेमभूषिते शशीमेघसमीपस्थो यथा जलधरागमे ततोऽर्धदिवसे प्राप्ते पूज्यमानस्ततस्ततः अयोध्यां प्राप्य काकुस्थो मध्यकक्षामवातरत् ततो विसृज्य रुचिरं पुष्पकं कामगामिनं विसर्जयित्वा गच्छेति स्वस्तिते स्त्विति च प्रभुः कक्षान्तरस्थितं क्षिप्रं द्वास्थं रामो ब्रवीद्वचः लक्ष्मणं भरतं चैव गत्वा तौ लघुविक्रमौ ममागमनमाख्याय शब्दापयतमाचिरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 82तमः सर्गः।